पटत्वादित्यत्र यद्यपि तद्गुणभेदाभावः उपरिष्टाश्च भावाः उच्यन्ते तस्य स्वरूपेणाधिगमनं न प्रसिद्ध्यति अत्र तद्गुणभेदाभावस्य ग्रहणेपि तस्य तद्गुणत्वस्वरूपत्वेपि तस्य प्रत्येकतात्वेन रूपेण स्वरूपसम्बन्धेन अधिगमनं कुतो न प्रसिद्ध्यति इति पुनः पृच्छामः स्वरूपेण साध्याभावाधिगमन अप्रसिद्ध्याव्याप्तिरिति खलु अव्याप्तिः लगत्येव तद्गुणभेदाभावस्य तद्गुणत्वस्वरूपत्वेपि तद्गुणत्वावच्छिन्न प्रतीतावच्छिन्नः तद्गुणत्वा अनतिरेकाच् तद्गुणत्वावच्छिन्न प्रतीतात्वावच्छिन्न प्रतीताभावः लक्षणघटको भवति तद्गुणत्वावच्छिन्न प्रतीतत्वा अभावत्वं तद्गुणभेदत्वावच्छिन्न व्यापकतावच्छिन्नं भवति तद्गुणत्वावच्छिन्न प्रतीतात्वावच्छिन्न प्रतीतता अभावः साध्यं व्यापकः तदभावः साहितावच्छिन्नतावच्छिन्न व्यापकतावच्छिन्न रूपावच्छिन्न प्रतीताभावः तादृशाभावः तद्गुणत्वावच्छिन्न प्रतीतास्वरूपः तस्य प्रतीतत्वस्य स्वरूपेण तद्गुणः चन्द्रगतवर्तित्वाभावः पटत्वे वर्तते इति लक्षणसमन्वयो भवति स्वरूपेणाधिकरणं प्रसिद्धमेव वर्तते स्वरूपेण साध्याभावाधिगमनं न प्रसिद्ध्यति चव्याप्तिः तद्वारणार्थम् अनुगतसम्बन्धनिर्वचनम् इत्यादि वचनं न प्रसिद्ध्यति न सङ्गतं भवति इति चेत् तद्गुणत्वावच्छिन्न प्रतीता तद्गुणत्वस्वरूपैव नातिरिक्त अतिरिक्तत्वे गौरवं वर्तते तद्गुणत्वावच्छिन्न प्रतीयुक्ता भावाभावस्य तद्गुणत्वावच्छिन्न प्रतीतास्वरूपत्वेन तद्गुणत्वावच्छिन्न प्रतीतायाः तद्गुणत्व अवच्छेदिकीभूत तद्गुणत्वस्वरूपत्वमेव तद्गुणत्वस्वरूपत्वे तद्गुणानुगसमवायेन गुणत्वस्वरूपमेवेति समवायेनैवाधिगमनं प्रसिद्ध्यति तद्गुणत्वावच्छिन्न प्रतीतायाः स्वरूपेण अधिगमनं न प्रसिद्ध्यति अतः स्वरूपेण साध्याभावाधिगमनं प्रसिद्ध्या अव्याप्तिः तद्वारणार्थम् अनुगतसम्बन्धनिर्वचनं सम्भवति इति इत्युक्तम् तत्र इत्युक्तम् न प्रसिद्ध्यति इति कथं न प्रसिद्ध्यति तद्गुणत्वावच्छिन्न प्रतीतायाः तद्गुणत्वस्वरूपत्वेपि तद्गुणत्वावच्छिन्न प्रतीतात्वेन रूपेण तस्य स्वरूपेणाधिकरणं तद्गुणयो भवति तद्गुणत्वावच्छिन्न प्रतीतात्वेन रूपेण तद्गुणत्वावच्छिन्न प्रतीतायाः अधिकरणं तद्गुणः तन्निरूपित हेतुतावच्छिन्नसम्बन्धावच्छिन्न वृत्तितात्वावच्छिन्न प्रतीताभावः पटत्वे वर्तते इति लक्षणसमन्वयो भवति अतः स्वरूपेण साध्याभावाधिकरणं न प्रसिद्ध्यति इत्यादिकथनम् असम्मतमेव इति पुनराशङ्का विदीति यदि प्रतीकतात्वेन रूपेण तद्गुणत्वावच्छिन्न प्रतीकतात्वेन रूपेण स्वरूपाधिकरणं मधुरानाथानाम् अभिमतं तदा घटत्वाभावान् पटत्वादित्यत्रापि घटत्वाभावाभावः घटत्वस्वरूपः स च घटत्वावच्छिन्न प्रतीकतास्वरूपः घटत्वस्वरूपत्वेपि तस्य स्वरूपेणाधिकरणत्वेन अधिकरणत्वात् प्रसिद्धामपि घटत्वावच्छिन्न प्रतीतात्वेन रूपेण घटत्वाभावाभावात्म घटत्वस्यापि प्रतीतात्वेन रूपेण साध्याभावाधिकरणं स्वरूपेणाधिकरणं प्रसिद्ध्यति इति अप्रसिद्धविधानम् असङ्गतं स्यात् स्वरूपेण साध्याभावाधिकरणं न प्रसिद्ध्यति च विधानम् असङ्गतं स्यात् अतः ग्रन्थकर्तॄणां महानुभावानां मधुरानाथानां
तद्गुणत्वावच्छिन्न प्रचोदितायाः तद्गुणत्वस्वरूपत्वे प्रचोदितात्वेन तस्य स्वरूपेणाधिकरणं प्रसिद्ध्यति इति अभिप्रायः तेषां नास्ति। तथा चेत् तद्घटत्वाभावस्य घटत्वस्वरूपत्वेन घटत्वावच्छिन्न प्रचोदितात्वेन तस्यापि स्वरूपेणाधिकरणं प्रसिद्ध्यति इति अप्रसिद्धविधानं तेषाम् असङ्गतमिति तेषाम् अभिप्रायः एतादृशो नास्ति। अतः तद्गुणत्वावच्छिन्न प्रचोदितात्वेन तस्याधिकरणं स्वरूपेणाधिकरणं तद्गुणः इति वक्तुं न शक्यते। अतः तदेवं प्रचोदितात्वेन रूपेण स्वरूपेणाधिकरणं वक्तुं न शक्यते इति वक्तुविषये साध्याभावनिष्ठाधीतायां साध्याभावत्वाविच्छिन्नत्वं निवेशयिष्यते उपरिष्टात्। साहितावच्छिन्नसम्बन्धावच्छिन्न साहितावच्छिन्नावच्छिन्न प्रचोदिता का अभावत्वावच्छिन्नाधीता निरूपिता निर्वच्छिन्नाधिकरणतावन्निरूपिता हेतुतावच्छिन्न संबंधावच्छिन्न वर्तितात्वावच्छिन्न प्रचोदिता का अभावो व्याप्तिः इति वक्ष्यते। साध्याभावनिष्ठाधीतायां साध्याभावत्वावच्छिन्नत्वस्य निवेशितत्वात् तद्गुणत्वावच्छिन्न प्रचोदितात्वेन रूपेण तस्य स्वरूपेणाधिकरणं प्रसिद्ध्यति इति वक्तुं न शक्यते। तद्गुणत्वावच्छिन्न प्रचोदितात्वावच्छिन्न स्वरूपसम्बन्धावच्छिन्न आधीतान्वितधिकरणतावतो इत्यर्थो लभ्यते। तथा वक्तुं न शक्यते। साहितावच्छिन्नसम्बन्धावच्छिन्न साहितावच्छिन्नकावच्छिन्न प्रचोदिता का अभावत्वावच्छिन्न आधीता निरूपितधिकरणता इत्येवं ततो निवेशितम्। गुणकर्मान्यत्विशिष्टसत्ताभावान् जातेः इत्यत्र गुणकर्मान्यत्विशिष्टसत्ताभावः भवति द्रव्ये जाते सत्त्वाद्व्यभिचार्ये अयं हेतुः। साध्याभावनिष्ठ प्रचोदिता का साध्याभावाभावनिष्ठ आधीतान्निरूपिता अधिकरणतावत् निरूपितवृत्तित्वाभावः इत्युक्तौ गुणकर्मान्यत्विशिष्टसत्ताभावाभावः गुणकर्मान्यत्विशिष्टसत्तास्वरूपः तन्निष्ठाधीता सत्तात्वावच्छिन्नाधीता तन्निरूपितधिकरणतावत् द्रव्यं भवति तद्वृत्तित्वमेव कर्मान्यत्विशिष्टसत्ताभावान् सत्ताभावाभावः गुणकर्मान्यत्विशिष्टसत्तास्वरूपः तदधिकरणं द्रव्यं तः गुणकर्मान्यत्विशिष्टसत्ताभावान् द्रव्यत्वात् गुणकर्मान्यत्विशिष्ट जातेः गुणं तत्र तदधिकरणं द्रव्यं सत्तात्वावच्छिन्नाधीतावत् द्रव्यं तद्वृत्तित्वमेव जातो वर्तते वृत्तित्वाभावो नास्ति अतिव्याप्तिः स्यात्। अतः साहितावच्छिन्नसम्बन्धावच्छिन्न साहितावच्छिन्नकावच्छिन्न प्रचोदिता का अभावत्वावच्छिन्न आधीतान्निरूपित अधीनतावन्निरूपित हेतुतावच्छिन्नसम्बन्धावच्छिन्न वृत्तितात्वावच्छिन्न प्रचोदिता का अभावो व्याप्तिः इति निष्कर्षः कृतः। गुणकर्मान्यत्विशिष्टसत्तात्वावच्छिन्न प्रचोदिता का अभावत्वावच्छिन्न आधीतान्निरूपित अधिकरणतावत् किं भवति गुणकर्मान्यत्विशिष्टसत्तात्वावच्छिन्न प्रचोदिता का अभावत्वावच्छिन्न गुणकर्मान्यत्विशिष्टसत्ताभावाभावः सत्ताभावः साध्यः खलु गुणकर्मान्यत्विशिष्टसत्तात्वावच्छिन्न प्रचोदिता का अभावत्वावच्छिन्न प्रचोदिता का अभावत्वावच्छिन्न अधीतान्निरूपितावत् गुणकर्मान्यत्विशिष्टसत्ताभावं द्रव्यमेव तद्वृत्तित्वं वर्तते जातो वृत्तित्वाभावो नास्ति इति नातिव्याप्तिः इति वक्तव्यम्। तथा च प्रकृते तद्गुणभिन्नं पटत्वादित्यत्र तद्गुणभेदाभावः तद्गुणत्वावच्छिन्न प्रचोदितात्वावच्छिन्न प्रचोदिता का अभावत्वस्य तद्गुणभेदत्वावच्छिन्न व्यापकतावच्छिन्नत्वेन तद्गुणत्वावच्छिन्न प्रचोदितात्वावच्छिन्न प्रचोदिता का अभावः साध्यतावच्छेदकावच्छिन्न व्यापकतावच्छेदक रूपावच्छिन्न प्रचोदिता का अभावो भवति। स च तद्गुणत्वावच्छिन्न प्रचोदिता स्वरूपः तादृशप्रचोदिता प्रचोदितात्वेन रूपेण स्वरूपेणाधिकरणं प्रचोदितायाः अधिकरणं प्रसिद्ध्यति तद्गुण एव इत्युक्तम्। तथा वक्तुं न शक्यते। साध्याभावत्वावच्छिन्नत्वमेव आधीतायां निवेशितम् प्रचोदितात्वावच्छिन्नाधीतावच्छिन्नतां न प्रसिद्ध्यति इति कृत्वा प्रचोदितात्वेन स्वरूपेणाधिकरणं प्रसिद्धयितुं न शक्यते इत्याशङ्का। तत्र घटत्वादीनां यः स्वरूपेणाधिकरणं न प्रसिद्ध्यति तद्गुणत्वादिरपि साध्याभावत्वेन स्वरूपेण वृत्तित्वं न प्रसिद्ध्यत्येव। अतः तत्र अव्याप्तिः अभिहिता। इति चेत् प्रचोदितात्वेन
అధికరణత్వం స్వరూపేణ ప్రతీతాత్వేనాధికరణత్వం స్వరూపేణ ప్రసిద్ధ్యతి సాధ్యాభావాభావత్వేన తు అధికరణం న ప్రసిద్ధ్యతి వినిగమనం నాస్తి అతః ప్రతీతాత్వేన స్వరూపేణ అధికరణం ప్రసిద్ధ్యత్యేవ అతః అప్రసిద్ధి నిబంధన అవ్యాప్తి తత్ర న సంభవతి తాదృశ అవ్యాప్తి పరిహారార్థం అవ్యాప్తిరేవ సంభవతి అవ్యాప్తి సంభవే అవ్యాప్తి పరిహారాయ సాధితావచ్ఛిక సంబంధావచ్ఛిన్న ప్రతియోగితాక సాధ్యాభావవృత్తి సాధ్యసామాన్య యా ప్రతియోగిత తాదృశ ప్రతియోగితావచ్ఛిక సంబంధేన సాధ్యాభావాధికరణత్వం వివక్షణీయమితి కథనం అసంగతమేవ ఇత్యాశంకాయాం సమాధానముచ్యతే మధురానాథస్య ఘటత్వాత్యంతాభావాన్ పటత్వాదిత్యత్ర ఘటత్వాభావత్వావచ్ఛిన్న స్వరూప సంబంధావచ్ఛిన్న ప్రతియోగితాకాభావస్య ఘటత్వస్వరూపస్య సంవాదినీవ అధికరణత్వం ప్రసిద్ధ్యతి స్వరూపేణాధికరణం న ప్రసిద్ధ్యతి అవ్యాప్తి కథనే తేషాం అభిప్రాయః కః ఇది శంకా తు అవశిష్యతే తత్ర సమాధానముచ్యతే ఘటత్వాభావప్రతియోగ స్వరూప సంబంధేన ఘటత్వాభావస్య యత్ర సాధ్యత తత్రైవ పటత్వహేతు అవ్యాప్తిదానే తేషాం తాత్పర్యం ఘటత్వాభావప్రతియోగ స్వరూప సంబంధేన ఘటత్వాభావాన్ పటత్వాత్ ఘటత్వాభావాన్ పటత్వాదిత్యత్ర శుద్ధస్వరూప సంబంధః సాధ్యతావచ్ఛిక సంబంధో న భవతి ఘటత్వాభావప్రతియోగ స్వరూప సంబంధేవ సాధ్యతావచ్ఛిక సంబంధః ప్రకృతే సాధ్యాభావ సాధితావచ్ఛికతావచ్ఛిన్న వ్యాపకతావచ్ఛిక రూపావచ్ఛిన్న ప్రచోదకాభావ ఇత్యుక్తం సాధ్యతావచ్ఛిక అవచ్ఛిన్న వ్యాపకతావచ్ఛిక రూపావచ్ఛిన్న ప్రచోదకాభావ ఇత్యుక్తౌ ఘటత్వాభావ ప్రతీక స్వరూప సంబంధేన ఘటత్వాభావాన్ పటత్వాదిత్యత్ర సాధ్యతావచ్ఛిక సంబంధః ఘటత్వాభావ ప్రతీక స్వరూప సంబంధః న తు శుద్ధస్వరూప సంబంధః పడత్వం సమవాయ సంబంధేన హేతుతావచ్ఛిక సంబంధ సమవాయ సంబంధ ఇదానీం సాయుధావచ్ఛికావచ్ఛిన్న వ్యాపకతావచ్ఛిక రూపావచ్ఛిన్న ప్రచోదకత్వం కథం సంపాదనీయం ఇది విచార్యతాం సాధ్యాధికరణం ఘటత్వాభావాధికరణం ఘటత్వాభావ ప్రచోదక స్వరూప సంబంధేన పటాధికం తత్ర ఘటత్వాభావ ప్రచోదక స్వరూప సంబంధేన ఘటత్వాభావాదిరిక్తం సర్వం నాస్తి ఇత్యభావః భవతి ఘటత్వాభావాదిరిక్త సర్వస్యాపి ఘటత్వాభావ ప్రతీక స్వరూప సంబంధః వ్యధికరణ సంబంధో భవతి ఘటభావత్వావచ్ఛిన్న ప్రతియోగితాభావః ఇత్యాదికం వక్తుం న శక్యతే ఘటత్వాభావ ప్రతీక స్వరూప సంబంధేన ఘటత్వాభావాతిరిక్త సర్వస్యాపి ఘటత్వాభావాధికరణే అభావ సంభవాత్ తథా చ సాహితావచ్ఛికావచ్ఛిన్న సాధ్యాధికరణే వర్తమానో అభావః ఘటత్వాభావ ప్రతీక స్వరూప సంబంధేన పడత్వాభావో నాస్తి ఘటత్వాభావో నాస్తి సర్వే అభావః తత్ప్రతీకావచ్ఛికం ఘటత్వాభావాభావత్వం వా అన్యద్వా భవతు ప్రతీకావచ్ఛికం అనవచ్ఛేదకం ఘటత్వాభావత్వమేవ ఘటత్వాభావ ప్రతీక స్వరూప సంబంధేన ఘటత్వాభావః ఘటత్వాభావాధికరణే పటాదో వర్తతే ఘటత్వాభావ ప్రతీక స్వరూప సంబంధేన ఘటత్వాభావాధికరణే పటాదో ఘటత్వాభావో నాస్తి ఇత్యభావో నాయాతి అన్యాభావస్య ప్రతీకావచ్ఛేదకం పటత్వకుర్యత్వాదికం భవతి అనవచ్ఛేదకం ఘటత్వాభావత్వం తదవచ్ఛిన్న ప్రతీకాభావః ఘటత్వాభావాభావః స ఘటత్వస్వరూప ఏవ తస్య అధికరణం స్వరూపేణ సుతరాం న ప్రసిద్ధ్యతి అతః సాహితావచ్ఛికావచ్ఛిన్న సాహితావచ్ఛిక సంబంధావచ్ఛిన్న ప్రతీకాభావస్య ఘటత్వాభావ ప్రతీక స్వరూప సంబంధావచ్ఛిన్న ఘటత్వాభావత్వావచ్ఛిన్న ప్రతీకాభావస్య ఘటత్వస్వరూపస్య ఘటత్వాభావ ప్రతీక స్వరూప సంబంధేన అధికరణం న ప్రసిద్ధ్యతి ఇది అవ్యాప్తి మధురానాథైః అభిహిత తాదృశ అవ్యాప్తి పరిహారార్థం సాహితావచ్ఛిక సంబంధావచ్ఛిన్న ప్రతీక సాధ్యాభావ వృత్తి సాధ్యసామాన్య యా ప్రతీక తాదృశ ప్రతీకావచ్ఛిక సంబంధేన సాధ్యాభావాధికరణత్వం వివక్షణీయమితి
सम्बन्धो निवेशितः अत्र तु बालानां बोधार्थं समन्वयः द्वित्रिपर्यायं कर्तव्यः भवति अन्यथा अत्र समन्वयः ज्ञातुं न शक्यते प्रागुक्तम् पुनरुच्यते पर्वतोन्हिमान्धूमादित्यत्र सम्बन्धस्य प्रसिद्धिः अनिवार्यरीत्या ज्ञातव्या साध्यावच्छेदसम्बन्धावच्छिन्न साहितावच्छेदकावच्छिन्न प्रतियोगिताभावः संयोगसम्बन्धावच्छिन्न वन्धित्यावच्छिन्न प्रतियोगिताभावः तस्य केवलसम्बन्धेनाधिकरणं ग्राह्यं साहितावच्छेदसम्बन्धावच्छिन्न प्रतियोगिताभाववृत्ति साध्यसामान्य प्रतियोगितावच्छेदसम्बन्धेनाधिकरणं ग्राह्यं तत्र कथं संयोगेन वन्हिर्नास्ति च भावः स्वरूपेण नास्ति संयोगेन वन्हिर्नास्ति च भावः स्वरूपेण नास्ति इति वन्यभावः ग्राह्यः साहितावच्छेदसम्बन्धावच्छिन्न साध्याभाववृत्तिः संयोगसम्बन्धावच्छिन्न वन्हित्वावच्छिन्न प्रतियोगिताभाववृत्तिः वन्हिसामान्या भावनिरूपितप्रतियोगिता न प्रसिद्ध्यते वन्यभावभावीयप्रतियोगितैव अत्र ग्राह्या भवति वन्यभावभावीयप्रतियोगिता कुत्र वर्तते वन्यभावे वर्तते तादृशप्रतियोगितावच्छेदसम्बन्धः स्वरूपसम्बन्धो भवति तेन सम्बन्धेन लक्षणघटकसाध्याभावाधिकरणं साहितावच्छेदसम्बन्धावच्छिन्न साहितावच्छेदकावच्छिन्न प्रतियोगिताभावस्य संयोगसम्बन्धावच्छिन्न वन्हित्वावच्छिन्न प्रतियोगिताभावस्य स्वरूपेणाधिकरणं जलहृदादिः तन्निरूपितवृत्तित्वं नीलशैवालादौ वृत्तित्वाभावः धूम्यवस्थिति लक्षणसमन्वयः व्यभिचारं यतिव्याप्तिरपि परिहर्तव्या स्वयं ज्ञातुं न शक्यते बालैः ज्ञातुं न शक्यते अतः निर्वचनम् अवश्यं कर्तव्यं परतो ध्रुवान्यदित्यत्र साहितावच्छेदसम्बन्धः संयोगसम्बन्धः संयोगसम्बन्धावच्छिन्न धूमत्वावच्छिन्न प्रतियोगिताभावः लक्षणघटकसाध्याभावः तस्य केन सम्बन्धेनाधिकरणं ग्राह्यम् इत्युक्तौ साहितावच्छेदसम्बन्धावच्छिन्न प्रतियोगिताभाववृत्ति साध्यसामान्ये प्रतियोगितावच्छेदसम्बन्धेन संयोगेन धूमो नास्ति च भावः स्वरूपेण नास्ति नाम तस्य उच्चारणं न्यायशास्त्रे गभीरमेवं कर्तव्यं भवति धूमत्वावच्छिन्न संयोगसम्बन्धावच्छिन्न प्रतियोगिताभावत्वावच्छिन्न स्वरूपसम्बन्धावच्छिन्न प्रतियोगिताभावः इति एवं रीत्या प्रतिपादनाभ्यासः जिज्ञासुभिः छात्रैः अवश्यं कर्तव्यः एवञ्च धूमत्वावच्छिन्न संयोगसम्बन्धावच्छिन्न प्रतियोगिताभावत्वावच्छिन्न स्वरूपसम्बन्धावच्छिन्न प्रतियोगिताभावः धूमाभावः तदीय प्रतियोगिता कुत्र वर्तते धूमाभावे वर्तते प्रतियोगितावच्छेदसम्बन्धः स्वरूपसम्बन्धः अनेन सम्बन्धेन साहितावच्छेदसम्बन्धावच्छिन्न साहितावच्छेदकावच्छिन्न प्रतियोगिताभावनिष्ठा धूमत्वावच्छिन्न संयोगसम्बन्धावच्छिन्न प्रतियोगिताभावनिष्ठा स्वरूपसम्बन्धावच्छिन्न आचरितानुपहिर्णतावत्तत्ताः खण्डो भवति तन्निरूपितभवितावच्छेदसम्बन्धावच्छिन्न वृत्तित्वं वह्निः वर्तते वृत्तित्वाभावो नास्ति अतः तत्र नातिव्याप्तिः घटत्वाभावान् पटत्वात् इत्यत्र घटत्वाभावस्वरूपेण साध्यः पटत्वं संवादिन हेतुः अत्र साहितावच्छेदसम्बन्धः स्वरूपसम्बन्धः तत्र स्वरूपसम्बन्धेन घटत्वाभावाभावः साध्याभावो भवति घटत्वं संवादेन नास्ति च भावः स्वरूपेण साध्यत्वेन गृहीतः घटत्वावच्छिन्न संवादसम्बन्धावच्छिन्न प्रतियोगिताभावः एव स्वरूपेण साध्यत्वेन अत्र गृहीतः वर्तते साध्याभाववृत्तिः साध्यसामान्या घटत्वाभावत्वावच्छिन्न स्वरूपसम्बन्धावच्छिन्न प्रतियोगिताभाववृत्तिः घटत्वाभावत्वावच्छिन्न स्वरूपसम्बन्धावच्छिन्न प्रतियोगिताभावः घटत्वाभावाभावः स च घटत्वस्वरूपो भवति तद्वृत्तिः साध्यसामान्या इत्युक्तौ अभावसाध्यकस्थले अभावनिरूपितप्रतीतायाः प्रसिद्धत्वात् पर्वतोन्हिमान् धूमादित्यादौ भावनिरूपितप्रतीतायाः अप्रसिद्धत्वेन वन्यभावाभावपर्यन्तं तत्र गन्तव्यम् अत्र तु घटत्वाभावस्यैव साध्यत्वेन साध्याभाववृत्तिः घटत्वाभाववृत्तिः साध्याभाववृत्तिः घटत्वाभावाभाववृत्तिः इत्युक्तौ घटत्वाभावाभावस्य घटत्वस्वरूपेण घटत्ववृत्तिः साध्यसामान्या या प्रतियोगिता घटत्वाभावनिरूपिता प्रतियोगिता तादृशप्रतियोगितावच्छेदकसम्बन्धः संवादसम्बन्धः भवति
समवायसम्बन्धेन एतावत्पर्यन्तम् लक्षणघटकम् न भवति परन्तु परिचायकमेव विरुक्त लक्षणघटकसाध्याभावनिष्ठ एतादृशसम्बन्धावच्छिन्नाधेयता इत्युक्तौ घटत्वत्वावच्छिन्न समवायसम्बन्धावच्छिन्न प्रतीयता का अभावत्वावच्छिन्न अभावत्वावच्छिन्न स्वरूपसम्बन्धावच्छिन्न प्रतीयता का अभावत्वावच्छिन्न समवायसम्बन्धावच्छिन्न अधेयतां च हेतावान् अर्थात् घटत्वाभावाभावस्य घटत्वस्य समवायनाधिकरणम् घटयो भवति तन्निरूपित हेतुतावच्छिन्नसम्बन्धावच्छिन्न वृत्तित्वाभावः इत्युक्तौ पटत्वे समवायसम्बन्धावच्छिन्न वृत्तित्वं नास्ति अतः वृत्तित्वाभावः तत्र वर्तते इति कृत्वा लक्षणसमन्वयो भवति घटान्योन्याभावान् पटत्वात् इत्यत्र कथं लक्षणसमन्वयः इति इच्छति तत्र वक्तव्यम् घटान्योन्याभावः घटभेदाभावः घटत्वस्वरूपः कुतः यत्र घटत्वाभावो नास्ति इति प्रतीतिर्वर्तते तत्र घटत्वाभावाभावः इति प्रतीतिर्वर्तते प्रतीतिसमनय्यस्य विषयसमनय्यनियामकत्वेन घटत्वप्रतीतिः यत्र वर्तते घटे अयम् घटः घटत्वाभावो नास्ति इति प्रतीतिः यत्र वर्तते कुत्र वर्तते घटे वर्तते प्रतीत्योः समनय्यम् प्रतीति विषयोः समनय्यनियामकम् अतः लाघवात् घटत्वाभावाभाव प्रतीतिविषयस्य घटत्वाभावाभावस्य घटत्वप्रतीतिविषयस्य घटत्वस्य ऐक्यम् स्वीकृतम् एवम् भेदाभावः भेदप्रतीतावच्छेदकस्वरूपः इत्युक्तम् घटः इति प्रतीतिः यत्र वर्तते तत्र घटभेदो नास्ति इति प्रतीतिरपि तत्र वर्तते घटभेदः कुत्र वर्तते घटातिरिक्तेषु सर्वेषु पदार्थेषु घटभेदः वर्तते घटभेदो नास्ति इति प्रतीतिः कुत्र वर्तते घटे घटप्रतीतिः कुत्र भवति घटे प्रतीतिसमनयित्यस्य विषयसमनयित्यनियामकत्वेन घटभेदाभावविषयकप्रतीतिविषयस्य घटभेदाभावस्य घटत्वप्रतीतिविषयस्य घटत्वस्य ऐक्यम् सत्र स्वीकृतम् तथा च घटान्योन्याभावान् पटत्वात् इत्यत्र लक्षणसमन्वयः कथम् इति भवति आशंका साध्याभाववृत्तिः घटभेदाभाववृत्तिः अन्योन्याभावानाम् भेद एव घटभेदाभावः घटत्वस्वरूपः घटत्ववृत्तिः घटभेदीया या प्रतीयता इत्युक्तौ घटभेदप्रतीयता कुत्र वर्तते घटे वर्तते घटभेदाभावः किं स्वरूपः घटत्वस्वरूपः घटत्वाच्चिन्ताभावान् पटत्वादित्यत्र साध्याभाववृत्ति साध्यामान्यीय प्रतीयता सुलभा जाता घटत्वाभावाभावस्य घटत्वस्वरूपत्वेन साध्याभाववृत्तिः घटत्ववृत्तिः साध्यामान्यीय घटत्वाभावीया प्रतीयता घटत्वनिष्ठा प्रतीयता सौलभ्येन स्वीकृता तत्र अत्र तथा न शक्यते घटभिन्नं पटत्वादित्यत्र घटभेदाभावः घटत्वस्वरूपः घटभेदीयप्रतीयता कुत्र वर्तते घटे वर्तते साध्याभावीयप्रती साध्याभावनिष्ठसाध्याभावप्रतीयता न प्रसिद्ध्यतीति तत्र कथं साध्याभाववृत्ति साध्यामानीयप्रतीयतावच्छेदकसम्बन्धेन साध्याभावादिघटत्वं गृहीत्वा लक्षणसमन्वयः आशंका तावत् परमवशिष्यते तत्र समाधानम् घटभेदाभावः इत्येतावत्पर्यन्तमेव न घटभेदाभावाभावपर्यन्तम् गन्तव्यम् घटभेदस्साध्यः घटान्योन्याभावः घटभेदः इति वैलक्षण्यम् नास्ति घटान्योन्याभावः इत्युक्ते घटभेद एव घटभेदः इत्युक्ते घटोन्योन्यभाव एव घटभेदाभावः घटत्वस्वरूपः खलु साध्याभाववृत्तिः घटभेदाभाववृत्तिः साध्यसामान्यया घटभेदाभावाभावीया या प्रतीयता इत्युक्तौ घटभेदाभावाभावीयप्रतीयता कुत्र वर्तते घटभेदाभावे वर्तते घटभेदाभावः घटत्वस्वरूपः साध्याभाववृत्तिः साध्यसामान्यया या प्रतीयता घटभेदाभावाभावीया प्रतीयता तादृशप्रतीयतावच्छेदकसम्बन्धः घटभेदाभावे घटत्वे विद्यमानप्रतीयतावच्छेदकसम्बन्धः समवायसम्बन्धो भवति तादृशसमवायसम्बन्धेन साहितावच्छेदकावच्छिन्न साहितावच्छेदसम्बन्धावच्छिन्न प्रतीयताभावस्याधिकरणम् किम् भवति घटभेदत्वावच्छिन्न स्वरूपसम्बन्धावच्छिन्न प्रतीयताभावस्य घटत्वस्य स्वरूपस्य समवायसम्बन्धेनाधिकरणम् घटत्वस्याधिकरणम् घटयो भवति तन्निरूपितहेतुतावच्छेदकसम्बन्धावच्छिन्न वृत्तित्वाभावः पटत्वे वर्तते इति लक्षणसमन्वयः भवत्येव
సాయితావచ్ఛిక సంబంధావచ్ఛిన్న సాయితావచ్ఛిక వచ్చిన జ్ఞాపకతావచ్ఛిక రూపావచ్ఛిన్న ప్రతీతాకాభావ సాధ్యాభావ ఇది వివక్షితః. అత్ర పర్వతోన్హిమాంధుమాది చిత్ర సాధ్యతావచ్ఛికావచ్ఛిన్న సాయితావచ్ఛిక సంబంధావచ్ఛిన్న ఆధీతానురూపిత అధికృతానురూపిత వర్తితావాన్ యోభావ తారసాభావ ప్రతీతానుచ్ఛికం సాధ్య వ్యాపకతావచ్ఛికం ఇది వక్తవ్యం. తథా చేత్ పర్వతోన్హిమాంధుమాది చిత్ర సంయోగ సంబంధావచ్ఛిన్న వన్యత్వావచ్ఛిన్న ఆధీతానురూపిత అధికృతావాన్ పర్వతః తత్ర విద్యమానో భావః వన్హిర్నాస్తి ఇత్యభావః కాలిక సంబంధేన వర్తతే. కాలిక సంబంధేన వర్తమాన వన్యభావీయ ప్రతీతావచ్ఛికమే వన్హిత్వం భవతి. సాయితావచ్ఛికావచ్ఛిన్న వ్యాపకతావచ్ఛిక రూపం వన్హిత్వం భవతి. అతః సాయితావచ్ఛికావచ్ఛిన్న వ్యాపకతావచ్ఛిక రూప ప్రసిద్ధ పర్వతోన్హిమాంధుమాదిత్యాదౌ అవ్యాప్తి స్యాత్. తాదృశ అవ్యాప్తి పరిహారార్థం సాధ్యాధికం రూపితవర్తితాయాం స్వరూప సంబంధావచ్ఛిన్నత్వం నివేశనీయం. స్వరూప సంబంధావచ్ఛిన్నత్వం నివేశే సాయితావచ్ఛిక సంబంధావచ్ఛిన్న సాయితావచ్ఛికావచ్ఛిన్న ఆధీతానురూపిత అధికరణతావన్నిరూపిత స్వరూప సంబంధావచ్ఛిన్న వర్తితావాన్ యోభావ తారసాభావ ప్రతీతావచ్ఛికం సాయితావచ్ఛికావచ్ఛిన్న వ్యాపకతావచ్ఛికం రూపం తదవచ్ఛిన్నాభావ సాధ్యాభావ ఇత్యేవం గ్రాహ్యం. పర్వతోన్హిమాంధుమాది చిత్ర సంయోగ సంబంధావచ్ఛిన్న వన్హిత్వావచ్ఛిన్న ఆధీతానురూపిత అధికరణతావాన్ పర్వతః తత్ర స్వరూప సంబంధేన విద్యమానో భావః ఇత్యుక్తౌ వన్యభావస్య కాలిక సంబంధేన తత్ర సత్వేపి సంయోగేన వన్హిర్నాస్తి ఇత్యభావః స్వరూపేణ పర్వతే న సంభవత్యేవ. తత్ర స్వరూప సంబంధేన విద్యమానో భావః ఘటాభావః తత్ప్రతీతావచ్ఛికం ఘటత్వం అనవచ్ఛేదకం వన్యత్వం తదవచ్ఛిన్న ప్రతీతాకాభావః వన్యత్వావచ్ఛిన్న వ్యాపకతావచ్ఛికమిత వన్యత్వావచ్ఛిన్న ప్రతీతాకాభావః సంయోగేన వన్యభావః తారసాభావాధికరణం జలహృదాదికం తన్నిరూపిత హేతుతావచ్ఛిక సంబంధావచ్ఛిన్న వృత్తిత్వం నీలశీవాలాదో వర్తతే వృత్తిత్వాభావః ధూమీ వర్తతే ఇది లక్షణ సమన్వయః. यदि साध्याधिकरण रूपित वृत्तितायां साध्याधिकरण रूपित वृत्तितायां स्वरूप संबंधावच्छिन्नत्वं निवेश्य सायुधावच्छेदक सायुधावच्छेदकावच्छिन्नं व्यापकतावच्छेदक अत्वं संपाद्यते. द्रव्यत्वाभावान् गुणत्वात् इत्यत्र गुणत्वाभावाभावस्यापि साध्यवति स्वरूपेण वर्तमान अभाव प्रतियोगित अनवच्छेदक गुणत्वाभावत्वावच्छिन्न प्रतियोगितावच्छेदकत्वेन लक्षण घटकतया साध्याभाववद्वृत्ति साध्यसामान्य प्रतियोगितावच्छेदक संबंधेन साध्याभावाधिकरणे गुणत्वस्य विद्यमानत्वात् अव्याप्तिः. तत्र तथा विव्रियते द्रव्यत्वाभावान् गुणत्वात् इत्येवं स्थलं वर्तते. द्रव्यत्वाभावान् गुणत्वात् इत्युक्तौ गुणत्वाधिकरणं गुणः. द्रव्यत्वाभावः स्वरूपसम्बन्धेन साध्यः. सायुधावच्छेदकावच्छिन्न व्यापकतावच्छेदक रूपावच्छिन्न प्रतीताकाभावः द्रव्यत्वाभावाधिकरणं गुणः. तन्निरूपित स्वरूपसम्बन्धावच्छिन्न वृत्तितावान्यो भावः इत्युक्तौ गुणत्वाभावाभावः न भवति. तस्य गुणत्वस्वरूपत्वेन समवायेन विद्यमानत्वात् स्वरूपसम्बन्धावच्छिन्न वृत्तितावान्यो भावः इत्युक्तौ द्रव्यत्वाभावः इत्यादिकं भवति. द्रव्यत्वाभावाधिकरणे गुणे विद्यमानभावः घटत्वाभावः पटत्वाभावः तत्प्रतीतावच्छिकं पटत्वं घटत्वाभावत्वं पटत्वाभावत्वं अन्यद्वा अनवच्छेदकं गुणत्वाभावत्वं तदवच्छिन्न प्रतीताकाभावः गुणत्वाभावाभावः लक्षणघटकः भवति. तादृश गुणत्वाभावाभावस्य गुणत्वस्य अधिकरणं गुण एव भवति. सायुधावच्छेदकावच्छिन्न व्यापकतावच्छेदक रूपावच्छिन्न प्रतीताकाभावनिष्ठ साध्याभाववृत्ति साध्यसामान्ये प्रतीतावच्छेदक सम्बन्धेनैव अधिकरणत्वस्य ग्राह्यत्वेन द्रव्यत्वाभावाभाववृत्ति द्रव्यत्वाभावनिरूपित प्रतीतावच्छेदक समवायसम्बन्धेन लक्षणघटक गुणत्वाभावाभावस्य गुणत्वस्याधिकरणं गुणः तन्निरूपित वृत्तित्वमेव गुणत्वे वर्तते. वृत्तित्वाभावो नास्ति चव्याप्तिः इति कृत्वा व्यापकतागर्भे साध्याधिकरणवृत्तित्वं न स्वरूपसम्बन्धेन ग्राह्यम्
परन्तु कथं तत्र अव्याप्तिपरिहारः इत्याशङ्का तावत् अवशिष्यते